ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाकृतो दृष्ट्वा युद्धाय समुपस्थितो दैवदत्स समागम्य दृष्टुमप्यागतोरणम् उभहम्य अब्रवीत् रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिवन्तं समुद्यन्तं देवासुर नमस्कृतं भोजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मकोगेशा तेजस्वी रश्मिभावनः एष देवांसुरगणान् लोकान् पादिकवस्तुभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदक्कालो यमस्यो यमांपतिः पितरो वसवस्साध्य यस्विनो मरुतो मनुः वायुर्वन्य प्रजाप्राणरुद्गर्ता प्रभाकरः आदित्य सविता सूर्य कखभूष कवस्तिमान् स्वर्णशत्रुशोभानोर्हिरण्यरेता दिवाकरः हरिदस्व सहस्रार्चि सप्तसप्ति मरीचिमान् तिमिरोन्मदनशम्भ दुष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भ शिशिर स्तबनो भास्करो रविः अग्निगर्भो शिशिरपुत्र शङ्खशिशिरनाशनः व्योमनामस्तमो वेदिर्किजिर्षामपारः गणं वृष्टि अमामृत्यो विन्ध्यवीधि प्लवङ्गमः आतपि मण्डले मृत्यु पिङ्गलः सर्वस्थापनः कविर्विश्व महातेजो रक्तसर्व भवद्भवः नक्षत्रग्रहताराणाम् अधिमो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्म नमस्तुते नमः पूर्वाय क्रिये पश्चिमाक्रिये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जय जय भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमो पद्म प्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मे चाना सुदेचाय सूर्याय आदित्यवस्य पार्श्वदे सर्वभक्षाय रौद्राय वंशे नमः तमोघ्नाय यमघ्नाय शत्रुघ्नाय मिदात्मने हृदघ्नघ्नाय देवाय ज्योतिषाम्बते नमः तप्तसामि कराभाय वह्नये विश्वकर्मणे नमस्तमोदिस्विघ्नाय हृदये लोकसाक्षिणे नासायत्येष वैभूतं तदेव सुदीपभुः पायत्येष तपत्येष वर्षत्येष कमस्तभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष शैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाच्च क्रतश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु कृत्येषु कान्तारेषु पयश्च कीर्तयन् पुरुषः कच्चिन्नावसेदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं दत्त्वा युद्धेषु विजयिष्यसि अस्मिन् महाबाहो रावणं तं वदिष्यसि एवमुक्ता ददागस्यो जगाम च यदा गतम् एतत्तुत्वा महातेजो नष्टशोको भवर्तदा तारयामास सुप्रीतो राघवप्रियदात्मवान् आदित्यप्रेक्षत्वात् परमर्ष महात्वान् त्रासम्य सुसुर्भूता धनुराधाय वीर्यवान् रावणं प्रेक्ष हृष्टात्मा युद्धाय समभागमत् सर्वे यद्येन महदा वदीदस्य सिद्धोऽभवत् अतर्वरदनीक्ष रामं मुदितमना परमं प्रविश्यमानः निश्चिचरपति संशयं विदित्वा सुरगणमध्ये गतो वचस्वरेति ओम मित्राय नमः रवे नमः सूर्याय नमः भानवे नमः ककाय नमः भूषणाय नमः हिरण्यगर्भाय नमः मरीचे नमः आदित्याय नमः सवित्रे नमः अर्काय नमः भास्कराय नमः ओम साया सुचलांबा समेत सूर्यनारायण स्वामिने नमः।